नमस्काराः सुहृदः। सिद्धान्तकौमुद्याम् अद्य चतुरशीतितमः पाठः वादिप्रकरणे आरभ्यते। चतुरशीतितमे पाठे उपदेशे त्वतः प्रणीतो भारद्वाजस्य इति सूत्रे व्याख्यातव्ये। विगते पाठे अचस्तास्वत्थल्यनितो नित्यम् इति सूत्रं व्याख्यातम्। तदनन्तरम् अस्ति इदं सूत्रं किम् उपदेशे त्वतः। अत्र सूत्रे पदद्वयम् एव वर्तते। उपदेशे इति सप्तम्येकवचनान्तम्, अत्वतः इति अत्वत् शब्दस्य पंचम्येकवचनान्तम्। यथा पूर्वसूत्रे अचः इति आक्षिप्तस्य धातोः विशेषणं, तथैव अत्रापि सूत्रे अत्वतः इति पदम् आक्षिप्तस्य धातोः विशेषणम्। अस्मिन् सूत्रे अचस्तास्वत्थल्यनितो नित्यम् इति सूत्रम् अचः इति पदवर्ज्यं संपूर्णम् अनुवर्तनीयम्। केवलम् अचः इति एकं पदं न अनुवर्तनीयम्। यतोहि अत्र अत्वतः इति वर्तते, अन्यत् संपूर्णं सूत्रम् अत्र अनुवर्त्यते। किंच तत्र सूत्रे यानि यानि अनुवृत्तानि कृतानि तानि अत्रापि अनुवर्तनीयानि। यथा गमेरिट् परस्मैपदेषु इति सूत्रात् इट् न वृद्धिभ्यश्चतुर्भ्यः इति सूत्रात् न, तासि च क्लिपः इति सूत्रात् तासि इति एतानि पदानि अनुवर्तनीयानि। तेन अस्यापि सूत्रस्य अर्थः तादृशः एव भविष्यति यादृशः अर्थः अचस्तास्वत्थल्यनितो नित्यम् इति सूत्रस्य अस्ति। परिवर्तनं केवलं तत्र अचः अजन्तात् इत्यस्य स्थाने अत्र अत्वतः इति अस्ति। अत्वतः इत्यस्य अर्थः कः? अत् तपरः अकारः वर्तते, तेन ह्रस्वः गृह्यते। अत् ह्रस्वः अकारः अस्ति। यस्य यस्मिन् वा स अत्वान् धातुः। यस्मिन् धातौ ह्रस्वः अकारः वर्तते स धातुः अत्वान्। यथा पच धातुः पकारोत्तरवर्ती अकारो वर्तते, भज धातुः भकारोत्तरवर्ती यकारो वर्तते, यज धातुः यकारोत्तरवर्ती अकारो वर्तते, मन धातुः मकारोत्तरवर्ती अकारो वर्तते। एतादृशाः अकारवन्तः ये धातवः ते अत्र गृह्यन्ते अत्वतः इति शब्देन। तर्हि सूत्रस्य अस्य अर्थः कः सञ्जातः? उपदेशे अत्वन्तु ये धातवः किंच तासौ नित्यम् अनिटः ये धातवः तेभ्यः धातुभ्यः परस्य फलः इडागमो न भवति, इण निषिध्यते। पूर्वसूत्रेण तु अजन्तात् धातोः परस्य फलः इण निषेधः कृतः। अनेन सूत्रेण अकारवन्तो ये धातवः तेभ्यः परस्य फलः इण निषेधः क्रियते। अतएव अर्थः विवृतः स्वयं वृत्तिकारेण
उपदेशे अकारवतस्तासौ नित्यानिटः परस्य थलः इण न स्यात्। स्पष्टः संजातः अर्थः। ये धातवः उपदेशे अकारवन्तः सन्ति। ये च धातवः तासौ लुटि लकारे नित्यम् अनिटः सन्ति। तेभ्यः धातुभ्यः परः यः लिटि लकारे मध्यम पुरुषैक वचने परस्मैपदे सिपः आदेशः थल तस्य थलः इडागमः यः प्राप्तः क्रादिनियमेन स इडागमः निषिध्यते अनेन सूत्रेण। उदाहरणं धातवस्तु उक्ताः केचन तेषां धातूनां लिटि लकारे मध्यम पुरुषैक वचने उदाहरणं दातव्यं। पच धातुः अकारवान् अस्ति। तासौ नित्यम् अनिट वर्तते, अनुदात्तः अस्ति। पक्ता इति रूपं भवति लुटि लकारे। अतः तस्य धातोः परस्य थलः इट निषिध्यते अनेन सूत्रेण। अग्रे भारद्वाज नियमेन विकल्पेन भविष्यति इति तु अन्या कथा। अत्र अनेन सूत्रेण तु इटः निषेधः कृतः। तर्हि निषेधपक्षे रूपं भवति पच धातोः पपक्थ, भज धातोः बभक्थ, यज धातोः इयष्ठ, वप धातोः उवप्थ, वस धातोः उवस्थ एवं प्रकारेण कानिचित् उदाहरणानि दत्तानि। सूत्रस्य अर्थः स्पष्टः जातः। द्वाभ्यां सूत्राभ्यां थलः इण निषेधः कृतः। यः इडागमः क्रादिनियमेन प्राप्तः तस्य इडागमस्य निषेधः आभ्यां सूत्राभ्यां विहितः। अचस्तास्वत् इति सूत्रस्यापि उदाहरणानि दत्तानि। यत्र इण निषेधो भवति अजन्तात् धातोः, यथा चि धातोः चिचेथ, नि धातोः निनेथ, हु धातोः जुहोथ, ध्रि धातोः बभर्थ, ह्री धातोः जहर्थ, स्मृ धातोः सस्मर्थ। अभ्यां द्वाभ्यां सूत्राभ्यां थलः इण निषेधः कृतः। अनन्तरं भारद्वाज नियमः उच्यते। अग्रिमं सूत्रं वर्तते ऋडितो भारद्वाजस्य। अत्रापि पदद्वयं वर्तते ऋडितः। अत्रापि ऋडिकारः तपरः वर्तते। ऋडिकारात् परः तकारः अस्ति। तेन तकारेण ऋडिकारः तपरः अस्ति। तपरत्वात् उच्चार्यमान समकालस्य ह्रस्वस्य विग्रहणं भवति। ऋडितः ऋडिकारान्तात् ह्रस्वान्तात् धातोः किं भवति? परस्य थलः इट न भवति। सूत्रस्य अस्य अर्थः। अत्रापि तानि पदानि अनुवर्तनीयानि। गमेरिट् परस्मैपदेषु इति सूत्रात् इट न वृद्भ्यश्चतुर्भ्यः इति सूत्रात् न तासि च क्लिपः इति सूत्रात् तासि अचस्तास्वत् थल्य निटो नित्यम् इति सूत्रात् तासुबत् थलि अनिटः नित्यम्। एतानि पदानि अत्रापि अनुवर्तनीयानि। तेन सूत्रस्य संपूर्णः अर्थः कः संजातः? यो धातुः उपदेशे ऋडिकारान्तः यश्च तासौ नित्यम् अनिट तस्मात् धातोः परस्य थलः इट न भवति। विचारयन्तु। यत्
अनेन सूत्रेण विधीयते इदागम निषेधः स तु पूर्वतः एव सिद्धः। ऋकारान्ताः ये धातवः सन्ति ते तु अजन्ताः एव सन्ति। ऋकारः अच वर्तते, अतः ऋकारान्ताः अर्थात अजन्ताः। अजन्तात् धातोस्तु थलः इण निषेधः अचस्तास्व थल्य निटो नित्यम इति सूत्रेण कृता एव। अनेनापि स एव क्रियते। ऋकारान्तात् धातोः परस्य थलः इण निषेधः। अनेन यत् कार्यं क्रियते तत् कार्यं तु पूर्वतः एव सिद्धम्। अतः सिद्धे सति आरम्भो नियमार्थः। तेन इदं सूत्रमपि नियमार्थम् अस्ति। कः नियमः क्रियते? ऋदन्तादेव थलो नेट भारद्वाजस्य मतेन। आचार्यस्य भारद्वाजस्य मतेन ऋदन्तादेव थलः इडागमः निषिध्यते। अर्थात ऋदन्त भिन्नाः ये अजन्ताः ये च अकारवन्तः येभ्यः परस्य थलः पूर्वोक्ताभ्यां सूत्राभ्यां इण निषेधो विहितः। स निषेधः भारद्वाज मतेन न भवति, केवलं ऋदन्तादेव भवति। ऋकारान्ताः ये धातवः सन्ति तेभ्यः परस्य थलः इण निषेधो भवति। भारद्वाजस्यापि मतेन भवति, अन्येषाम् आचार्याणाम् अपि मतेन भवति। तेन किं सिद्धं? ऋकारान्ताः ह्रस्व ऋकारान्ताः ये धातवः सन्ति तेभ्यः परस्य थलः इडागमः कस्यापि आचार्यस्य मतेन न भवति। अतः ऋकारान्तात् परः थल अनिट भवति। चकर्थ, जहर्थ, बभर्थ, ससर्थ, सस्मर्थ एतेषु प्रयोगेषु कुत्रापि थलः इट न भवति। यः क्रादिनियमेन प्राप्तः सोऽपि न भवति। जहर्थ इत्यत्र प्राप्तः क्रादिनियमेन, क्रादिनियमेन क्री श्री भ्री व्री एतेभ्यः चतुर्भ्यः एव ऋकारान्तेभ्यः परस्य इण निषेधः कृतः लिटि। अन्ये ये ऋकारान्ताः सन्ति तेभ्यः परस्य तु इडागमः विहितः। क्रादीनां चतुर्णां ग्रहणं नियमार्थं प्रकृत्याश्रयः प्रत्याश्रयो वा यावान् इण निषेधः स लिटि चेत् तर्हि क्रादिभ्यः एव। क्रादिभ्यः भिन्नाः ये ऋकारान्ताः अपि धातवः तेभ्यः परस्य थलः इट प्राप्तः। तस्य निषेधः द्वाभ्यां सूत्राभ्यां कृतः। अचस्तास्व थल्य निटो नित्यम् उपदेशे त्वतः इति सूत्राभ्यां। तत्र अयं ऋतो भारद्वाजस्य इति सूत्रः, सूत्रशब्दः पुल्लिङ्गोऽपि अस्ति। सूत्रः इति कथनेन न ज्ञातव्यं यत् अशुद्धम् उच्चार्यते। सूत्रः सूत्रं द्वयोः लिङ्गयोः प्रयोगो भवति। ऋतो भारद्वाजस्य अयं सूत्रः नियमयति, नियमं करोति। किं नियमं करोति? ऋदन्तादेव परस्य थलो नेट। अर्थात ऋदन्त भिन्नाः ये अजन्ताः ये च अकारवन्तः तेभ्यः परस्य थलः इड भवति। कस्य मतेन भवति? भारद्वाजस्य मतेन भवति। अर्थात अन्येषाम् आचार्याणां मतेन न भवति। तेन विकल्पः सिद्धः। केषां विकल्पः सिद्धः? ऋकारान्त भिन्नाः ये अजन्ताः ये च अकारवन्तः तेषां धातूनां थलि इड विकल्पः सिद्धः। नित्यं निषेधः कुत्र सिद्धः?
ऋकारान्ताः ये धातवः तेभ्यः परस्य थलः नित्यं सर्वेषां मतेन इण निषेधः सिद्धः। अजंत भिन्नाः ऋकारांत भिन्नाः अजंत भिन्नाः अकारवत् भिन्नाः ये धातवः तेभ्यस्तु नित्यम इट भवति क्रादिनियमेन विभेदित विदधातुः अजन्तोऽपि नास्ति अकारवान् अपि नास्ति अतः तस्मात् परस्य थलः नित्यम इट भवति विभेदित एवमेव चिच्छेदित तुद् धातोः तुतोदिथ नुद् धातोः नुनोदिथ एते धातवः अजन्ताः अपि न सन्ति अकारवन्तः अपि न सन्ति अतः एभ्यः धातुभ्यः परस्य थलः इट् नित्यं भवति। थल विषये बुद्धौ काचित् स्पष्टता आयाता कस्य थलः इट् सर्वथैव न भवति कस्य थलः इट् विकल्पेन भवति कस्य थलः इट् नित्यं भवति इति स्पष्टता जाता। कस्य थलः इट् न भवति ऋकारान्तात् धातोः परस्य थलः इट् न भवति कस्य थलः विकल्पेन भवति ऋदन्त भिन्नाः ये अजन्ताः अकारवन्तश्च धातवः तेभ्यः परस्य थलः इड् विकल्पेन भवति। कस्य नित्यं भवति अजन्त भिन्नाः अकारवत् भिन्नाः ये धातवः तासौ नित्यं अनिटः तेभ्यः अपि परस्य थलः इट् क्रादिनियमेन नित्यमेव भवति। एवं प्रकारत्रयं जातं थल विषये केवलं थल विषये इदं प्रकारत्रयम् थलं विहाय अन्ये ये लिडादेशाः बलाद्यार्धातुकाः सन्ति तेषां विषये न तेषां विषये तु ये क्रिश्री भ्रीभ्री स्तुद्रु सुश्रुवः सन्ति अष्टौ धातवः तेभ्यः परस्य बलाद्यार्धातुकस्य लिडादेशस्य नित्यम् इण निषेधः तेभ्यः अष्टाभ्यः अन्ये ये धातवः सन्ति तेभ्यः सर्वेभ्यः परस्य खलतिरिक्तस्य लिडादेशस्य बलाद्यार्धातुकस्य इडागमो भवति नित्यम्। तत्र पक्षद्वयम् अथल विषये पक्षत्रयम् स्पष्टता जाता। एवं प्रकारेण चत्वारि सूत्राणि सन्ति क्री श्री भ्री भ्री स्तु द्रु श्रु श्रुवो लिटि इति एकं येन क्रादिनियमः क्रियते। क्रादिनियमः प्रसिद्धः अस्ति अनेन सूत्रेण कृतः। द्वितीयं सूत्रम् अस्ति अचस्तास्वथल्यनिटो नित्यम् अनेन अजन्तात् धातोः परस्य थलः इण निषेधः क्रियते। तृतीयं सूत्रम् अस्ति उपदेशे त्वतः अनेन सूत्रेण ह्रस्वाकारवन्तो ये धातवः तेभ्यः परस्य थलः इण निषेधः क्रियते। चतुर्थं सूत्रम् अस्ति ऋडितो भारद्वाजस्य अनेन सूत्रेण नियम्यते यत् ऋकारान्तादेव परस्य थलः इण निषेधो भवति। ऋकारान्त भिन्नेभ्यः अजन्तेभ्यः अकारवद्भ्यश्च धातुभ्यः परस्य थलः इट् विकल्पेन भवति। भारद्वाज मते भवति अन्य मते न भवति एवं प्रकारेण विकल्पः सिद्धः। एतेषां चतुर्णां सूत्राणां यः समुदितः अर्थः स अर्थः ग्रंथकारेण कौमुदीकारेण कारिकया संगृह्यते। चतुर्भिः सूत्रैः यः अर्थो विहितः तस्य संपूर्णस्य अर्थस्य संग्रहः अस्यां कारिकायां विद्यते। इमां कारिकां स्मृत्वा वयं स्पष्टतया जानीमः यत्
लिटि लकारे कुत्र कुत्र इडागमो भवति कुत्र न भवति इति। का कारिका त उच्यते अयमत्र संग्रहः अत्र एषु चतुर्षु सूत्रेषु अधीतेषु शत्सु अयम अर्थ संग्रहः संजातः, विषय संग्रह संजातः। कः संग्रहो जाता है? अजंतो कारवान वा यस्, अजंतो कारवान वा यस् तास्य निट खलिवेडयम् हृदंत ईदृंग नित्या निट क्राद्यन्यो लिटिषेड भवेत्। अजंतः अकारवान वा यो धातुः, यो धातुः अजंतः अकारान्तः इकारान्तः उकारान्तः ऋकारान्तः यश्च धातुः अकारवान् यत्र धातौ अकारः विद्यते पच यज इत्यादि। तेभ्यः धातुभ्यः परस्य थलः इड विकल्पेन भवति यदि स धातुः तासौ नित्यानिट वर्तते। यदि तासौ नित्यानिट नास्ति तर्हि एते सूत्रे तत्र न प्रवर्तेते। उभयोः अपि सूत्रयोः वर्तते तासौ नित्यम् अनिटः। प्रत्युदाहरणं दत्तं, प्रत्युदाहरणं दत्तं। श्वः अचस्तास्वत् इति सूत्र व्याख्यावसरे नित्यम् इति पददानस्य किं प्रयोजनं, तासौ इति कथनस्य किं प्रयोजनम् इति उक्तं। तथैव उपदेशे त्वतः इत्यत्रापि मंतव्यम्। अत्रापि तासौ इति कथनस्य किं प्रयोजनं, तासौ इति किमर्थम् उक्तं। यदि तासौ इति नोच्येत तदा किं स्यात्? ग्रह उपादाने अयं धातुरस्ति अकारवान्, अयं धातुः सन प्रत्यय विषये नित्यम् अनिट वर्तते। ग्रहीतुम् इच्छति जिगृक्षति, तत्र इटः निषेधो भवति केन? सनि ग्रह गुहोश्च इति सूत्रेण। ग्रह धातोः परस्य सनः नित्यम् इण निषेधो भवति। तो सनि तु अयं नित्यम् अनिट वर्तते, परन्तु तासौ सेट अस्ति। ग्रह धातुः उदात्तः अस्ति, ग्रहीता इति लुटि रूपं भवति। तासौ अनिट नास्ति, अतः अस्मात् धातोः परस्य थलः इण निषेधो न भवति। किं रूपं भवति? जग्रहीत, जग्राह जग्रहतुः जगृहतुः जगृहुः जग्रहीत जगृहतुः जगृह जग्राह जग्रह जगृहीव जगृहीम। तासौ इति कथनस्य प्रयोजनं। नित्यम् इति किमर्थम् उक्तं? तासौ यदि अनिट अस्ति, नित्यम् अनिट नास्ति, तथापि इण निषेधो न भवति। यथा अंजु व्यक्ति रक्षण कांति गतिषु धातुः वर्तते उदित, उदित्वात् अस्य बलाद्यार्धातुकस्य इड विकल्पो भवति। स्वरति सूति सूयति धूयोदितो वा। उदितः धातोः परस्य बलाद्यार्धातुकस्य इड विकल्पेन भवति। अंजु इति धातुः उदित अस्ति, उदित्वात् लुटि अपि तासि अपि इड विकल्पेन भवति। इट पक्षे अंजिता इड भावे अंक्ता इति रूपं भवति। तो यतो हि अयं धातुः तासौ नित्यम् अनिट नास्ति, अनिट अस्ति किन्तु पाक्षिकः अनिट अस्ति, नित्यम् अनिट नास्ति। अतः नित्यम् इति कथनेन आनञ्जितः इत्यत्र इदं सूत्रं न प्रवर्तते। उपदेशे त्वतः इति सूत्रम् आनञ्जितः इत्यत्र
न प्रवर्तते। अत्र इड विकल्पेन भवति केन स्वरति सूति सूयति धूयोदितो वा इति सूत्रेण उदित्वात्। अनेन सूत्रेण उपदेशेत्वतः इत्यनेन निषेधो न भवति। एवं प्रकारेण अर्थः जातः ये धातवः तासौ नित्यम् अनिटः सन्ति, किंच ये धातवः ऋडिकारान्त भिन्नाः अजन्ताः सन्ति। ऋडिकारान्तानां तु अन्यः पक्षः, ऋडिकारान्त भिन्नाः अजन्ताः तासौ नित्यम् अनिटः ये धातवः सन्ति ये च अकारवन्तः सन्ति तेभ्यः धातुभ्यः परस्य थलः इड विकल्पेन भवति। अजन्तो कारवान् वा यस् तास्यनिट् तासि अनिट् थलि वेडयम् थलि वा इट् अयम्। थल प्रत्यय विषये अयम् धातुः एतादृशः धातुः कीदृशो धातुः ऋडिकारान्त भिन्नः अजन्तः अकारवान् च धातुः थलि विकल्पेन इटम लभते। कह न लभते ऋडिदन्त ईदृङ् नित्यानिट्। ईदृक् ईदृक् अर्थात तासौ नित्यम अनिट यह ऋडिदन्तः ऋडिकारवान् धातुः सः नित्यम अनिट भवति थलि यतो हि तत्र भारद्वाज मतेनापि इट न भवति अन्येषाम् आचार्याणां मतेनापि इट न भवति। ऋडिकारान्ताः यावन्तोऽपि धातवः सन्ति ते सर्वे थल विषये नित्यम् अनिटः सन्ति। तत्र एकः अपवादः व्रीधातोः उक्तः। व्रीधातोः स्थली इडागमो भवति। कथं भवति? बभूथा ततन्थ जगृम्भ ववर्धेति निगमे इति वेदे बवर्धेति प्रयोग निपातनात् लोके इडागमः ज्ञाप्यते। इड रहित थल प्रयोगः वेदे भवति बवर्थ इति अर्थात लोके न भवति अर्थात लोके इडागमः भवति। जब बवरिथ इति प्रयोगं विहाय अन्ये यावन्तोऽपि ह्रस्व ऋडिकार अन्ताः धातवः सन्ति तेभ्यः तासौ नित्यम् अनिटः इत्यपि सर्वत्र योजनीयम्। परस्य थलः इडागमो नित्यमेव न भवति। ऋदन्त ईदृङ् नित्यानिट्। प्राद्यन्यो लिटि षेड् भवेत्। किंच अष्टौ धातवः ये उक्ताः त्रिश्री भ्रीभि इति सूत्रे ते धातवः लिटि लकारे सर्वेषु वलाद्यार् धातु प्रत्ययेषु अनिटः एव भवन्ति। त्रि श्री भ्री भ्री स्तु द्रु श्रु श्रु एभ्यः धातुभ्यः परस्य लिटः लिडादेशस्य कस्यापि वलाद्यार् धातुकस्य इडागमो न भवति। क्रादिभ्यः अन्ये ये धातवः सन्ति ते सर्वेपि धातवः अनुदात्ताः सन्तोपि शेटकाः भवन्ति लिटि लकारे। क्राद्यन्यो लिटि शेड् भवेत्। क्राद्यन्यः यः धातुः स धातुः लिटि लकारे शेट् भवति इडागमो भवति तस्य। विभेदिथ अत्र नित्यम् इडागमो भवति। विविदिव विविदिम क्रादिनियमेन नित्यम् इडागमो भवति। तुतोदिथ तुतुदिव तुतुदिम नुनोदिथ नुनुदिव नुनुदिम क्रादिनियमेन नित्यम् इडागमो भवति। न च स्तु ध्रुवादीनाम् अपि थलि विकल्पः संख्यः। क्राद्यन्यो लिटि शेट् भवेत् इत्युक्तम्। तत्र प्रश्नः जायते। अनेन क्राद्यन्यो लिटि शेट् भवेत् इति वचनेन ज्ञायते यत् क्रादयः ये अष्टौ धातवः सन्ति तेभ्यः परस्य थलोपि इडागमो न भवति। किन्तु अत्र शङ्क्यते
स्तुद्रुवादीनाम् अपि थलि विकल्पः तु द्रु श्रु श्रु एते चत्वारः धातवः अजन्ताः सन्ति अजन्तत्वात् तासौ नित्यम् अनिटः सन्ति तस्मात् अचस्तास्व थल् यनिटो नित्यम् इति सूत्रेण थलः निषेधः प्राप्यते अतस्य च ऋडितो भारद्वाजस्य इति सूत्रेण विकल्पो भवति भारद्वाज मतेन इड भवति अन्य मतेन न भवति ततेन इड विकल्पः स्यात् चतुर्भ्यः स्तु द्रु श्रु श्रु एभ्यः परस्य थलः इड विकल्पेन कथं लोच्यते इति प्रश्नः कृतः तस्य उत्तरं दीयते न शङ्क्यः कुतः अचस्तास्वत् इति उपदेशे त्वतः इति च योगद्वय प्रापितस्यैव हि प्रतिषेधस्य भारद्वाज नियमो निवर्तकः ऋडितो भारद्वाजस्य अनेन नियमेन इण निषेधस्य निवृत्तिः भवति काभ्यां सूत्राभ्यां प्राप्तस्य इण निषेधस्य निवृत्तिर्भवति अचस्तास्वत् थल्यन्तितो नित्यम् इति सूत्रेण प्राप्तः यः निषेधः तस्य निवृत्तिर्भवति उपदेशे त्वतः इति सूत्रेण प्राप्तः यः निषेधः तस्य निवृत्तिर्भवति किन्तु क्री श्री भ्री व्री स्तु द्रु श्रु श्रुवोलिति इति सूत्रेण यः निषेधः प्राप्तः तस्य निवृत्तिर्न भवति क्री श्री भ्री व्री इति सूत्रेण स्तु द्रु श्रु श्रु इत्येभ्यः धातुभ्यः परस्य लिडादेशस्य सर्वस्य वलाद्यार्धातुकस्य इण निषेधः कृतः तस्य निषेधस्य बाधकः भारद्वाज नियमो नास्ति कस्य बाधकः अस्ति अचस्तास्वत् इति उपदेशे त्वतः इति सूत्राभ्यां प्राप्तस्य निषेधस्य बाधकः अस्ति अतः स्तु द्रु इत्यादयः ये चत्वारः धातवः सन्ति तेभ्यः परस्य थलः भारद्वाज नियमेन इडागमो न भवति अतएव उक्तं क्राद्यन्यः सेड् भवति क्रादयस्तु अनिट् अनिट् भवति क्रादयस्तु अनिटः भवन्ति क्रादयः अष्टौ धातवः लिटि लकारे सर्वथा अनिटः सन्ति क्राद्यन्याः ये धातवः सन्ति ते ते सेटो भवन्ति किमर्थम् अचस्तास्वत् इति उपदेशे त्वतः इति सूत्राभ्यां प्रापितस्यैव निषेधस्य भारद्वाज नियमः निवर्तकः उच्यते अनन्तरस्य इति न्यायात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा अनया परिभाषया अनन्तरौ यौ इमौ सूत्रौ आभ्यां सूत्राभ्यां विहितः यः प्रतिषेधः तस्यैव प्रतिषेधस्य निवारकः भारद्वाज नियमः न तु व्यवहितः यः क्रादि नियमः तस्य निवर्तकः तेन प्रकरण प्राप्तः धातुः कः अजादेशः वि धातुः वि धातोः अजन्तात् परस्य थलः इन निषेधः प्राप्तः अचस्तास्वत् थल्यनितो नित्यम् इत्यनेन तस्य ऋडितो भारद्वाजस्य इति सूत्रेण नियमेन विकल्पः कृतः भारद्वाज मतेन इडागमो भवति इडागमे कृते वि वि इथ वि धातोः इकारस्य गुणे अयादेशे विवइथ इति रूपम् पक्षे विवेथ इत्यपि रूपम् एवं च थली रूपद्वयं जातं विवइथ विवेथ इति अग्रे लिटि लकारे अस्य धातोः विधातोः रूपाणि थली विवइथ विवेथ इति रूपद्वयम् अथुसि बिभ्यथुः थस्य अकारादेशे विव्य उत्तम पुरुषैक वचने मिपो अणलि अणलः णित्व विकल्पेन विवाय विवय णित्व पक्षे वृद्धि णित्वा भाव पक्षे गुणः वसि मसि च विव्यव विव्यम क्रादि नियमेन नित्यम् इति भवति एवं च अज धातोः लिटि लकारे वि इति आदेश पक्षे रूपाणि जातानि
विवाय विव्यतुः विव्युः विवैथ विवेथ विव्यथुः विव्य विवाय विवय विव्युव विव्युम। अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।